शान्तरूपोऽनन्दश्री जिदमन्युर्भयावहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सप्तदाचार प्राणदः प्रणवः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादिगः भूर्भुवस्वस्वस्थार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभोग्यज्ञकृत्यज्ञे यज्ञभोग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्या आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी शङ्खबृन्नन्दकी चक्री चारङ्गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधौ विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः।